श्रीमद्भगवद्गीता चतुर्थोऽध्यायः ज्ञानयोगः श्रीभगवानुवाच इमम् विवस्वते योगम् प्रोक्तावानहमव्ययम् विवस्वान्मनवे प्राहामरुरिक्षाकवे ब्रवीत् एवम् परम्पराप्रप्तमिमम् राजर्षयो विदुः सकाले महता योगो नष्टः परन्तप स एवायम् मया तेद प्रोक्तः पुरातनः भक्तोऽसीमे सखा चेति रहस्यम् हेतदुत्तमम् अर्जुन उवाच अपरम् भवतो जन्म परम् जन्मविवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत परन्तप अजोऽपि सन्नव्याव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामदिष्टाय सम्भवाम्यात्ममायया यदा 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 हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्तानम् अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो हिवेति तत्त्वतः त्यक्त्वादेहम् पुनर्जन्मा नैति मामेति सोऽर्जुन वीतरागा भयक्रोधा मन्मया मापुपाश्रितः बहवो ज्ञातपसा पूता मद्भावमागताः ये यता माम् प्रपद्यन्ते तांस्तत्यैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः काकङ्क्षतः कर्मणाम् सिद्धिम् यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्मविभागशः तस्या कर्तारमपि माम् विद्यकर्तारमव्ययम् न माम् कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति माम् एवम् ज्ञात्वा कृतम् कर्म पूर्वैरपि मुमुक्षिभिः कुरु कर्मैव तस्मात् त्वम् पूर्वैः पूर्वतरम् कृतम् किम् कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि ज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यम् बोधव्यम् च विकर्मणाः अकर्मणश्च बोधव्यम् कर्मणो गतिः पश्येद पश्येदकर्म कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषोऽ सयुक्तकृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिता ज्ञानानिदग्धकर्माणम् तमाहुः पण्डितम् बुधाः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्य विप्रवृतोऽपि नैव किञ्चित् करोति सः निराशीर्यचित्तात्मत्यक्त्यसर्वपरिग्रहः शारीरम् केवलकर्म कुर्वन्नाप् नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धवसीदौ च कृत्वापि न गतसङ्गस्य मुक्तस्य ज्ञानमस्तीत चेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणम् ब्रह्म हविर्ब्रह्माज्ञौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म दैवमेव परे यज्ञम् योगिना पर्युपासते ब्रह्माज्ञवपरे यज्ञम् यज्ञेनो वैप जुह्वति श्रोतादीनिन्द्रियाण्यन्ये संयामाग्निषु जुह्वति शब्दादीन् विषयान्यन्या इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगाज्ञौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तुपयोज्ञयोगयज्ञास्ततापरे स्वाध्यायज्ञानयज्ञाश्च यत यतयः संशिव्रताः अपाने जुह्वति प्राणम् प्राणे पानम् ततापरे प्राणापानगतिरुद्वा प्राणायामापरायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वे पेते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनम् नायो लोकस्तस्य ज्ञस्य कुतोऽन्यः पुरुसत्तम एवं बहुविधा मुखे कर्मजान् विदितान् सर्वानेवम् ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद्याज्ञाज्ञा न यज्ञः परन्तप सर्वम् कर्माखिलम् पार्थे ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिना सत्त्वदर्शिनः यज्ञात्वन पुनोर्मोहमेवं यास्यसि पाण्डव येना भूतान्यशेषेण द्रक्ष्यस्यात्मनतो मयि आपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनेव ऋजिनं सन्तरिष्यसि यतेतांसि समिदोऽग्नि भर्मास्मात्सात्कुरोत् तेऽर्जुन ज्ञानाग्नि सर्वकर्माणि बस्मत्सात्कुरुते तथा न हि ज्ञानेन सदृशम् पवित्रमिहि विद्यते तत् स्वयम् योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाम् लभते ज्ञानम् तत्परः संयतेन्द्रियः ज्ञानम् लब्ध्वा पराम् शान्तिम् अचिरेणाधिगच्छति आज्ञाश्र श्रद्धानश्च संशयात्मा विनश्यति नायम् लोकोऽस्ति न परो संशयात्मनः सुखम् संशयात्मनः योगसन्न्यस्त्यकर्मणाम् संशयम् आत्मवन्तम् न कर्माणि निबध्नन्ति धनञ्जय तस्मदज्ञानसम्भूतम् हृत्सं ज्ञानासीनात्मनः चित्त्वम् आतिष्ठोतिष्ठत भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम شترت اد شترت